नमस्कारः मित्राणि। संस्कृतसप्ताहस्य तृतीयदिनस्य शुभाशयाः। अद्य वयं काश्चन लेखनसामग्रीणां नामानाम् अभ्यासं कुर्मः। सुधाखण्डः, रब्बर्बन्धः, निर्यासः, पत्रभारः, अन्तःपेटिका, रन्ध्रिका, मृदुमुद्रा, मापिका, लेपनपट्टिका, लेखनी, अङ्कनी, वर्णलेखनी, योजिनी, पत्रसूची, मार्जनी, कर्तरी, पुस्तकम्, उत्पीठिका, श्वेतपत्रं, दंशकं, लेखनपीठं, कृष्णफलकम्। पुनः आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।